ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदयविश्वेशं विधाय गुरुवन्दनं बालानां सुख क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चार श्रीकृष्णाख्यं परं महा ध्यात्वा गोवर्धनसुधीस्तनुते न्यायभूमिम्। तर्हि ह्यः सन्निकर्षाणां परिचयः जातः। एवं प्रथम प्रत्यक्षं नाम इदानीं द्रव्यचाक्षुषं प्रति द्रव्यप्रत्यक्षे कथं कार्यकारणभावः इत्यपि उक्तं। तत्र द्रव्यवृत्तिलौकिकविषयतासम्बन्धेन चाक्षुषत्वावच्छिन्नं प्रति नाम चाक्षुषप्रत्यक्षं प्रति चक्षुस्संयोगः समवायेन कारणम् इत्युक्तम्। अस्य अभ्यासः अपि कर्तव्यः इति उक्तम्। अद्य किञ्चित् अग्रे गच्छामः। द्रव्य समवेत समवेत वृत्ति लौकिक विषयता संबंधेन नास्ति वा? ततः प्राग द्रव्य समवेत वृत्ति लौकिक विषयता संबंधेन चाक्षुषत्वावच्छिन्नं प्रति चक्षुस्संयुक्त समवायस्य कारणत्वम्। नाम इदानीं द्रव्ये द्रव्यं नाम घटादिकं, घटादौ विद्यमान रूपादि प्रत्यक्षं प्रति इत्यर्थः। रूपादि प्रत्यक्षे कः सन्निकर्षः कारणं भवति इत्युक्तौ चक्षुस्संयुक्त समवायः भवति इति चिन्तितम्। तत्र तर्हि रूपे केन संबंधेन रूप विषयक ज्ञानं संबध्यते, रूपेण सह केन संबंधेन संबध्यते इत्युक्तौ विषयता संबंधेन एव। किन्तु सा विषयता कुत्र अस्ति इत्युक्तौ रूपे अस्ति इति वक्तव्यं। तर्हि रूपं कुत्र अस्ति? घटे अस्ति। अतः घटः किं? द्रव्यम्। अतः द्रव्यं नाम घटः, द्रव्य समवेतः समवेतं भवति रूपम्। अतः द्रव्य समवेत वृत्ति नाम घट वृत्ति, घट समवेत रूप वृत्ति इत्यर्थः। नाम रूपे विद्यमान इत्यर्थः। द्रव्य समवेत वृत्ति, वृत्ति वृत्तित्वं कुत्र उच्यते? विषयतायां। तथा च द्रव्य समवेत वृत्ति या लौकिक विषयता नाम चाक्षुष विषयता अथवा प्रत्यक्ष विषयता, तेन संबंधेन रूप प्रत्यक्षं रूपेण सह संबध्यते। अतः इदानीं प्रत्यक्षं विषयेण सह संबद्धं, तस्मिन्नेव च विषये चक्षुस्संयुक्त समवाय सन्निकर्षः अस्ति इत्यतः कार्यकारणयोः सामानाधिकरण्यम् आगतम् इत्यतः तत्र रूप प्रत्यक्षे इदं कारणं भवति। चक्षुस्संयुक्त समवायः स्वरूप संबंधेन कारणं भवति इति उच्यते। यतः संयोगस्य चेत् समवायः सम्बन्धः कारणदावच्छेदकः, समवायस्य चेत् समवायः केन संबंधेन भवति इत्युक्तौ स्वरूप संबंधेन भवति इत्युच्यते। अतः तत्र एवमेव अनन्तरं किमस्ति? द्रव्य समवेत समवेत वृत्ति लौकिक विषयता संबंधेन चाक्षुषत्वावच्छिन्नं प्रति। इदानीं कुत्र गतम्? इदानीं तदनन्तरं रूपे विद्यमान रूपत्व प्रत्यक्षे इत्यर्थः। यथा च रूपे विद्यमान रूपत्वम्। इदानीं रूपं द्रव्ये विद्यते, अतः द्रव्य समवेत गुण समवेत, गुणसमवेतः कः? गुणसमवेता जातिः, का? रूपत्व जातिः। तथा च द्रव्य समवेत समवेत वृत्तिः, वृत्तिनी या विषयता। द्रव्य समवेते गुणे समवेते समवेतायां जातौ विद्यमाना या लौकिक विषयता इति अत्र अर्थः। तथा च अत्रापि वस्तुगत्या लौकिक विषयता इत्येव वक्तुं शक्यते, किन्तु सा विषयता कुत्र अस्ति इति विशिष्य निर्देशार्थम् अत्र एवं रूपेण द्रव्य समवेता द्रव्य समवेत समवेता इत्यादिकम् उच्यते। च द्रव्य समवेत समवेत वृत्ति लौकिक विषयता संबंधेन चाक्षुषत्वावच्छिन्नं प्रति नाम चाक्षुष प्रत्यक्षं प्रति चक्षुस्संयुक्त समवेत समवायस्य कारणत्वं। चक्षुस्संयुक्त समवेत समवायः अयं सन्निकर्षः स्वरूप संबंधेन कारणं भवति इत्यर्थः। तथा च एवं रीत्या अत्र कार्यकारणयोः सामानाधिकरण्यं सम्पादितम्। एवं द्रव्यवृत्ति लौकिक विषयता संबंधेन त्वाच प्रत्यक्षत्वावच्छिन्नं प्रति त्वक् संयोगस्य कारणत्वम्। एतावता चक्षुरिन्द्रियं स्वीकृत्य तत्र उदाहरणं निरूपितम् अस्ति। इदानीं त्वगिन्द्रियं स्वीक्रियते, तदा च घटादि त्वाच प्रत्यक्षं प्रति द्रव्यत्वाच प्रत्यक्षे किं कारणं? त्वक् संयोगः कारणं। तत्रापि पुनः कार्यकारणभावः कथं वक्तव्यं?
द्रव्यवृत्ति लौकिक विषयता संबंधेन त्वाच प्रत्यक्षं प्रति त्वक् संयोगः समवाय संबंधेन कारणम् इत्येवं रीत्या वक्तव्यम्। एवमेव द्रव्य समवेत उष्टत्वादि जाति प्रत्यक्षे द्रव्य समवेत समवेत द्रव्य समवेत विषयक त्वाच प्रत्यक्षे नाम द्रव्य समवेत विषयक नाम अत्र स्पर्शः स्वीकृतः उष्ण स्पर्शः अथवा शीत स्पर्शः द्रव्य समवेत शीतोष्णादि स्पर्श विषयक त्वाच प्रत्यक्षं प्रति त्वाच प्रत्यक्षे त्वक् संयुक्त समवायस्य कारणत्वम् एवं द्रव्य समवेत शीतोष्णादि स्पर्श समवेत स्पर्शत्वादि त्वाच प्रत्यक्षं प्रति इत्यर्थः। त्वाच उष्णत्वादि जाति प्रत्यक्षे त्वाच प्रत्यक्षे त्वक् संयुक्त समवेत समवायस्य कारणत्वम् इति त्वगिन्द्रियस्थले उच्यते। अनन्तरम् अंतरिन्द्रियस्थले इदानीम् आत्मनि कथम् इदानीं सुखदुःखादीनां ज्ञानस्य वा कथं प्रत्यक्षं भवति इत्यत्र उच्यते। एवम् आत्ममानसे मनस्संयोगस्य कारणत्वं नाम अत्र आत्ममानसे आत्मविषयक प्रत्यक्षं कथं भवति केनेन्द्रियेण भवति इत्युक्तौ मनोरूप मन इन्द्रियेण भवति इति उच्यते। मन इन्द्रियेण आत्मनः प्रत्यक्षं भवति। इदं वस्तुगत्या यदि वेदान्तवासना अस्ति चेत् आत्मनः प्रत्यक्षं भवति वा इति जिज्ञासा भवति। आत्मनः प्रत्यक्षं भवति चेत् तदुत्तरं संसार एव नास्ति खलु इति भवेत्। किन्तु अत्र अहम् इत्यस्य खलु जानामि पठामि गच्छामि इत्यादि स्थलेषु सर्वत्रापि आत्मा विषयः। तत्र उत्तमपुरुषप्रयोगः यदा अस्माभिः क्रियते तदा उत्तमपुरुषस्य विषयः कः नाम तत्र कदा उत्तमपुरुषस्य प्रयोगः भवति इत्युक्तौ आत्मानम् उद्दिश्य। अतः तत्र आत्मप्रत्यक्षं कदा केवल आत्मप्रत्यक्षं तु कदापि न भवति। इदं तु तत्र स्पष्टं ज्ञातव्यमस्ति। केवलम् आत्मनः प्रत्यक्षं न भवति किन्तु ज्ञानादि विशिष्टतया एव आत्मनः प्रत्यक्षं भवति। आत्मनि ये योग्य विशेषगुणाः सन्ति, योग्य नाम इन्द्रियवेद्याः इन्द्रियवेदनशीलाः ये गुणाः भवन्ति तेषां सत्त्वे एव तद्विशिष्टतया एव आत्मनः प्रत्यक्षं भवति। नाम सुख दुःख इच्छा द्वेष ज्ञान एतादि विशिष्टतया एव एतेषां गुणानां विशिष्टतया एव आत्मनः प्रत्यक्षं भवति। कदापि केवलस्य आत्मनः प्रत्यक्षं न भवति। किन्तु आत्मनः प्रत्यक्षे कः सन्निकर्षः इति चेत् मनस्संयोगः सन्निकर्षः तत्र कारणं भवति। एवम् आत्ममानसे मनस्संयोगस्य कारणत्वम् आत्मसमवेत सुखादि मानसे नाम सुखादि विषयक मानस प्रत्यक्षे मनस्संयुक्त समवायस्य कारणत्वम् आत्मसमवेत समवेत सुखत्वादि मानसे आत्मसमवेत सुखत्वादि मानस प्रत्यक्षे च मनस्संयुक्त समवेत समवायस्य कारणत्वम् इति एवं रीत्या अत्र निरूपणं कृतम्। रामकृष्ण आत्मसमवेत समवेतो नाम आत्मसमवेतः नाम आत्मनि आत्मसमवेतः आत्मसमवेतं सुखं सुखं तत्समवेतं ఏమండి రామకృష్ణ గారు అర్థమైంది. అంటే ఆత్మనః మనస్సంయోగేన ఏవ జ్ఞానం భవిష్యతి इति अभिप्रायः। तत्र मोक्षेपि तदा एव वा? न इदानीं आत्ममनस्संयोगस्य ज्ञानसामान्यं प्रति कारणत्वमस्ति तदन्यत्। किन्तु अत्र इदानीम् आत्मविषयकमानसप्रत्यक्षम् अहम् इत्यस्ति खलु। अहम् इति प्रत्यक्षे आत्मसंयोगः अपेक्षते एव, किन्तु तत्र सन्निकर्षः कः इति इदानीं निरूपणं तावदेव। नाम इदानीं सर्वस्यापि ज्ञानस्य उत्पत्तौ आत्मनस्संयोगः असमवायिकारणं भवति इत्यत्र नास्ति संशयः। समवायिकारणं किम् असमवायिकारणं किम् इति चेत् आत्मा समवायिकारणं भवति,
मनः आत्ममनस्संयोगः असमवायिकारणं भवति। किन्तु मानसप्रत्यक्षे तदपि द्रव्यविषयकमानसप्रत्यक्षे मनसा किं द्रव्यं ज्ञातुं शक्यते इत्युक्तौ तत्र मनः आत्मा एक एव। अन्यद् यद्यत् यो यः अपि ज्ञायते यद्यत् द्रव्यं ज्ञायते तत्सर्वमपि ज्ञानविषयतया एव ज्ञायते। नाम घटं जानामि पटं जानामि इत्युक्तौ घटविषयकज्ञानवान् अहम् इत्युच्यते। तत्र घटः पटो वा ज्ञाने विषयः, न तु साक्षात् मनसा तत् गृह्यते इति नैयायिकानां अवगत नैयायिकानां प्रक्रिया एवमस्ति। वेदान्ते तु भिन्ना एव प्रक्रिया अस्ति। इत्येतावत्पर्यन्तं चक्षुषः त्वचः एवं मनसश्च निरूपणं कृतं। नाम तत्र कथं त्वाच प्रत्यक्षं मानसप्रत्यक्षं एवं चाक्षुषप्रत्यक्षं च भवति इत्युक्तं। किमर्थमुक्तम् इत्युक्तौ एतानि त्रीण्येवेन्द्रियाणि नाम चक्षुस्त्वं मनांसि तदेव उच्यते अत्र। द्रव्यग्राहकाणीन्द्रियाणि चक्षुस्त्वं मनांसि त्रीण्येव द्रव्यग्राहकाणि भवन्ति। नाम द्रव्यम् इदं किं द्रव्यम् इत्युक्तौ केन इन्द्रियेण ज्ञातुं शक्यते? चक्षुरिन्द्रियेण उत त्वगिन्द्रियेण। मन इन्द्रियेण इति अन्तर्विषये प्राधान्यतया बहुत्र बाह्यविषयेषु तावत् चक्षुषा वा ज्ञायेत स्पृष्ट्वा वा त्वगिन्द्रियेण वा ज्ञायेत इत्याशयः। तर्हि अन्यानि यानि इन्द्रियाणि विद्यन्ते किं घ्राण रसन श्रवणानि तु गुणादिग्राहकाणि गुणग्राहकाण्येव भवन्ति। इदानीं रसनेन्द्रियेण यदा किञ्चित् स्थाप्यते तत्र केवलं रसः एव ज्ञायते, घ्राणेन्द्रियेण गन्धः एव ज्ञायते। तत्र द्रव्यं किमिति अस्माकं वस्तुगत्या ज्ञानं तु अन्यथा एव भवति। तत् पुष्पस्य चेत् पुष्पं चक्षुषा दृश्यते अस्माभिः, तद् रोस् वा भवतु यत्किञ्चित्, तस्य गन्धः घ्राणेन्द्रियेण गृह्यते। घ्राणेन्द्रियेण रोस् इति नैव ज्ञायते, घ्राणेन्द्रियेण तस्य अयं गन्धः नाम पुष्पविशेषस्य अयं गन्धः इत्येव ज्ञायते, न तु पुष्पविशेषमिदम् इति कदापि ज्ञातुं शक्यते। गन्धेन सर्वदा अस्माभिः पुष्पस्य अनुमानमेव क्रियते, न तु पुष्पं केवलं चक्षुर्निमील्य अस्माभिः ज्ञातुं न शक्यते। इदं कुत्र स्फुटं भवति इत्युक्तौ इदानीं जातान्धः कश्चित् भवति, नाम उत्पत्तिप्रभृति सः अन्धः एव अस्ति। सः इदं किं पुष्पम् इत्युक्तौ सः जानाति, इदं मल्लिका, इदम् अन्यत् इति सः जानाति, किन्तु कथं भवति इत्युक्तौ सः नैव जानाति। नाम अस्पृष्ट्वा केवलं रोस् कथं भवति, मल्लिका कथं भवति इत्युक्तौ सः नैव जानाति, सः केवलं गन्धं जानाति। इति तादृशस्थलविशेषेषु इदं विशिष्य अस्माभिर्ज्ञातुं शक्यते। गुणादिग्राहकाणि तत्र रसनघ्राणयोः रसगन्ध तद्गत जातिग्राहकत्वेन तृतीययोः सन्निकर्षयोरेव रसगन्धादिप्रत्यक्षे कारणत्वं वाच्यं। नाम किमपि नास्ति, रसनेन्द्रियेण रसस्य ग्रहणे कीदृशसन्निकर्षः? रसनेन्द्रियसंयुक्तसमवायः। एवमेव घ्राणेन्द्रियेण गन्धप्रत्यक्षे गन्धसंयुक्तसमवायः इति तत्र कारणं भवति। एवमेव तद्गतजातिप्रत्यक्षे च संयुक्तसमवेतसमवायः इति तत्र सन्निकर्षः तत्र अपेक्षितं भवति इत्युच्यते। श्रवणेन्द्रियस्थले तदर्थमेव इतोपि सन्निकर्षद्वयम् उच्यते, समवायः समवेतसमवायः इति। श्रवणेन्द्रियस्य आकाशरूपत्वेन नाम किमुक्तं? कर्णशुष्कुल्यवच्छिन्नं नभश्रोत्रमित्युक्तमित्यतः आकाशः एव श्रवणेन्द्रियमित्यतः शब्दस्य आकाशगुणत्वेन शब्दगुणकम् आकाशम् इत्युच्यते। अतः शब्दः एकः एव विशेषगुणः आकाशे विद्यते। अतः गुणगुणिनोश्च समवायात् श्रवणेन्द्रियेण समं शब्दस्य समवायः सन्निकर्षः, शब्द समवेत तथा च समवाय सन्निकर्षः इत्येव तावदेव तत्र तत्रापि कार्यकारणभावः संसाधनीयश्चेत् किं द्रव्यसमवेतवृत्तिलौकिकविषयता इत्येव वक्तव्यं। यतः शब्दस्यैव प्रत्यक्षमित्यतः द्रव्यसमवेतवृत्तिलौकिकविषयता सम्बन्धेन श्रावणप्रत्यक्षं प्रति समवायस्य स्वरूपसम्बन्धेन कारणत्वम् इत्येव वक्तव्यं। तत्रापि कार्यकारणभावः शब्द समवेत शब्दत्व जाति विषयक श्रावण प्रत्यक्षे समवेत समवायस्य हेतुत्वं च बोध्यम् इति एतावत् पर्यन्तं
पञ्चानामपि सन्निकर्षाणां निरूपणं जातम्। एतावत्पर्यन्तं सन्देहाः सन्ति चेत् पृच्छन्तु, अन्यथा अग्रे गच्छामः। चिन्मयि? नास्ति महोदय, अवगतम्। इदानीम् अन्तिमः अस्ति विशेषणविशेष्यभावः इति सन्निकर्षः इति। कस्य प्रत्यक्षे इति चेत् अभावप्रत्यक्षे इति। अभावप्रत्यक्षे विशेषण इदानीं तावत्पर्यन्तं किञ्चित् मूलं ह्यः न पठितं खलु। किं चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः, घटरूपप्रत्यक्षे संयुक्तसमवायः, चक्षुः संयुक्ते घटे रूपस्य समवायात्। इदं सर्वं प्रायः पठ्यते चेदेव अवगम्यते, यतः विवरणं सर्वम् अपेक्षितं पूर्वमेव उक्तं। रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवायः सन्निकर्षः, चक्षुः संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात्। श्रोत्रेण शब्दसाक्षात्कारे समवायः सन्निकर्षः, कर्णविवरवृत्त्याकाशस्य श्रोत्रत्वात्। कर्णविवरवृत्त्याकाशस्य नाम कर्णशष्कुल्यवच्छिन्न आकाशस्य इत्याशयः। श्रोत्रत्वात् शब्दस्य आकाशगुणत्वात् गुणगुणिनोश्च समवायात्। शब्दत्वसाक्षात्कारे समवेत समवायः सन्निकर्षः, श्रोत्र समवेते शब्दे शब्दत्वस्य समवायात्। एतावत्पर्यन्तं जातम्। अभावप्रत्यक्षे विशेषणविशेष्यभावः सन्निकर्षः, अभावप्रत्यक्षे विशेषणविशेष्यभावः सन्निकर्षः तत्र कारणं भवति। विशेषणविशेष्यभावो नाम विशेषणता सन्निकर्षः इत्यर्थः। विशेषणता इति अन्तिमः नाम इदानीं पञ्चापि सन्निकर्षाणाम् अन्ते, पञ्चसन्निकर्षाणाम् अन्ते विशेषणता इति यदा स्थाप्यते तदानीम् अभावप्रत्यक्ष नाम संयुक्तविशेषणता, संयुक्तसमवेतविशेषणता, संयुक्तसमवेतसमवेतविशेषणता, समवेतविशेषणता, समवेतसमवेतविशेषणता। वस्तुतः अत्र पञ्चसन्निकर्षाः खलु सन्ति। किमर्थम् अत्र एकः एव सन्निकर्षः परिगणितः, एकः एव एकत्वेन एव किमर्थं परिगणनम् इति चेत् एतेषां पञ्चानामपि अनुगमः सम्भवति इत्यतः। अनुगमः नाम विशेषणता सन्निकर्षत्वेन रूपेण अनुगमः सम्भवति इत्यतः यद्यपि पञ्चसन्निकर्षाः सन्ति तथापि तेषां पृथक् परिगणना न कृता। अभावसाधकानां सन्निकर्षाणां समेषाम् एकं कूटं कृतं, तत्र कूटः कृतः, गणः सम्पादितः। पञ्चसन्निकर्षेषु मध्ये संयोगस्थाने संयुक्तपदं घटयित्वा समवायस्थाने समवेतपदं घटयित्वा अभावस्थले निर्वाक्यं। तैरेव उक्तं सिंपल फार्मुला। संयोगः इति यत्र अस्ति तत्र संयुक्त इति पदं कर्तव्यं, समवाय इति यत्र अस्ति तत्र समवेत इति परिवर्त्य तदुत्तरं विशेषणता इति। संयुक्ता प्लस विशेषणता समवेता प्लस विशेषणता इति कर्तव्यं। तर्हि पञ्चसन्निकर्षाः लभ्यन्ते। तर्हि इदानीम् आद्यसन्निकर्षः कः भवति? संयुक्तविशेषणता। इदं कुत्र? तथा हि द्रव्याधिकरणक अभाव प्रत्यक्षे। द्रव्य अधिकरणक अभाव प्रत्यक्षे। द्रव्यमेव अधिकरणं यस्मिन् प्रत्यक्षे तद्भवति द्रव्य अधिकरणक अभाव, क्षम्यतां, द्रव्यमेव अधिकरणं यस्य अभावस्य। अभावः द्रव्याधिकरणकः। द्रव्याधिकरणकः इत्यस्य कः अर्थः? द्रव्ये विद्यमानः इत्यर्थः। द्रव्ये विद्यमानः अभावः द्रव्याधिकरणकः अभावः भवति। नाम इदानीं भूतले घटो नास्ति, तर्हि घटाभाववत् भूतलं जातं। भूतलं किं? द्रव्यं। तत्र तदेव अधिकरणम्, आधारः, आश्रयः यस्य अभावस्य। सः अभावः घटाभावः भूतल अधिकरणकः भवति, अतः द्रव्याधिकरणकः भवति। घट इन्द्रियसंयुक्तविशेषणता। इदानीं चक्षुषा अभावः घटे भूतले घटो नास्ति इति ज्ञातव्यं चेत् कः सन्निकर्षः? संयुक्तविशेषणता। चक्षुस्संयुक्त भूतले विद्यमानत्वं। भूतले खलु विशेषणं सः अभावः। भूतले विद्यते इत्यस्य कः आशयः इत्युक्तौ भूतले विशेषणं। विशेषणतया नाम अभावः यदा कदापि वा भवतु कञ्चित् आश्रित्येव तिष्ठति। केवलः अभावः इति कदापि न भवति। कुत्र इत्येव उच्यते अस्माभिः। नास्ति इत्युक्तौ कुत्र इति भवति। किं नास्ति, कुत्र नास्ति। अतः किञ्चित् अधिकरणकमेव भवति, अधिकरणक एव अभावः भवति इत्यतः तत्र यदि द्रव्यम् अधिकरणं चेत् संयुक्तविशेषणता इति तत्र सन्निकर्षः।
द्रव्य समवेत अधिकरणक अभाव प्रत्यक्षे। द्रव्य समवेतं नाम किम्? इदानीं घटे रूपमस्ति, इदानीं नीलघटं स्वीकुर्मः अथवा क्षम्यताम्, इदं स्वीकुर्मः, घटे रूपमस्ति, रूपे रूपत्वमेव अस्ति, रसत्वमस्ति वा? रसत्वं नास्ति, रूपे रसत्वं नास्ति, अतः रूपे रसत्वं नास्ति इति अभावप्रत्यक्षमेव। रूपे रसत्वं नास्ति इति तर्हि रसत्वाभाववद् रूपम् इति तत्र प्रत्यक्षं भवति। अतः तत्र रसत्वाभावः अधिकरणकः अस्ति। रूपञ्च द्रव्यसमवेतम्, अतः द्रव्यसमवेत अधिकरणक अभाव प्रत्यक्षे, नाम द्रव्यं घटः, घटसमवेत रूप अधिकरणक रसत्वाभाव प्रत्यक्षे इंद्रिय संयुक्त समवेत विशेषणता। चक्षुः संयुक्त घट समवेत रूप विशेषणता इति अयं सन्निकर्षः तत्र कारणं भवति। एवं द्रव्य समवेत समवेताधिकरणक प्रत्यक्षे, नाम इदानीं रूपत्वं स्वीकुर्मः, रूपत्वे रूपत्वं नास्ति, रूपत्वे रूपत्वं नास्ति, तदेव स्वीकुर्मः। पुनः रूपत्वे घटः नास्ति, घटः अपि नास्ति रूपत्वे, भूतले घटः अस्ति, रूपत्वे घटः नास्ति, यत्किञ्चित् भवतु। एवं रीत्या अस्ति इत्युक्तौ निरूपयितुं क्लेशः, नास्ति इत्युक्तौ बहवः पदार्थाः न भवन्ति, अतः तत्र क्लेशः नास्ति। अतः रूपत्वाधिकरणक अभाव प्रत्यक्षे संयुक्त समवेत समवेत विशेषणता सन्निकर्षः तत्र कारणं भवति। इंद्रिय संयुक्त समवेत समवेत विशेषणता च सन्निकर्षः। यथा घटे पटत्वाभावः संयुक्त विशेषणतया गृह्यते, घट समवेत घटत्वादौ पृथ्वीत्वाभावः संयुक्त समवेत विशेषणतया गृह्यते, घट समवेत समवेत रूपत्वादौ नीलत्वाभावश्च संयुक्त समवेत समवेत विशेषणतया गृह्यते इति संक्षेपः। अत्र सर्वं प्रसिद्धमेव, अत्र किमपि तत् क्लेशः नास्ति। भूतलं घटाभाववदित्यत्र चक्षुः संयुक्ते भूतले घटाभावस्य विशेषणत्वात् एवं सन्निकर्ष षट्कजन्यं ज्ञानं प्रत्यक्षं तत्करणमिन्द्रियं तस्मादिन्द्रियं प्रत्यक्ष प्रमाणमिति सिद्धम्। इंद्रियस्य इंद्रियमेव तत्र प्रत्यक्ष प्रमाणम्, एतत् प्रमाण करणकम् इदमेव इंद्रियमेव कारणं यस्य ज्ञानस्य तदपि प्रत्यक्षमेव। प्रत्यक्ष करणकं पुनः प्रत्यक्षं भवति इति प्रत्यक्षखण्डः परिसमाप्तः अनेन। यदि अवगतः वा, सन्देहः सन्ति चेत् पृच्छन्तु। अवगतं महोदय। अवगतः? तर्हि एकः घट्टः समाप्तः।